अथ षोडशोऽध्यायः। श्रीभगवानुवाच अभ्यं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् मया भूतेष्वलो लुप्त्वं माधवं हि तेजक्षमा धृतिः शौचं मद्रोहो नातिमान्यता भवन्ति सम्पदं दैवीमभिजातस्य भारत दम्भो दर्पविमानश्च क्रोधपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धयासुरीमता मासुचः सम्पदं दैवीमभिजातोऽसि पाण्डव द्वौ भूतस्वर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरसः प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नात्याचारं न सत्यमतेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतानि दृष्टिनवष्टभ्यं नष्टात्मानो प्रबुद्धया प्रभवन्त्युग्रकर्माणः छायाया जगतो हिता काममाश्रित्य दुष्पूरं नम्भमानोन्मदान्विता मोहात् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रता चिन्तामपरिमयां च प्रलयां तामुपासत कामभोगकर्माणः कृतावदति निश्चिता आशापाशसमुद्धा कामक्रोध च परायणा इहन्ते कामभोगार्थमन्यायनाथसंशयान् इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असो मया हतः शत्रुः हनिष्ये च परानपि ईश्वरोऽहं भोगी स्थितोऽहं बलवान् सुखी अद्योटबीजावानस्मि कोऽन्यो सति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिता अनेकचित् विभ्रान्ता मोहजालसंवृता प्रसन्ता कामभोगेषु प्रतिवसन्तु व्यसूयका आत्मा सम्भवितास्तब्धा धर्मानमदान्विता यजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामक्रोध च परायणा इहन्ते कामभोगार्थमन्यायनाथसंशयान् तान् दुषता क्रूरान् संसारेषु नराधमान् क्षिपामयजस्रं भुवनासुरीसेव योनिषु आसुरीयोनिमापन्ना वृथा जन्मनि जन्मनि मामा प्राप्त एव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशन्नात्मनः कामक्रोधसखालो तस्मादेतत्त्यजेत एते विमुक्तः कौन्तेय तमोदारस्त्रिभिर्नरः आचार्यत्यात्मनः शोषदयाति परां गतिं यः शास्त्रीमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्माच्च छात्रां प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोत्तमं कर्म कर्तुमिहार्हसि।